जय जय आजितमन्तकाः जय जानिष्कलङ्कलो विभो जय जया तीर्थङ्कर जय जया देवी मे सुखं दद्या जय दुर्तिविनाश नमस्ते वरभव्यां भोजसूर्य नमस्ते स्मरदर्पार नमस्ते वरगुणचिन्तामणिधर नमस्ते। ओम पूर्ण स्वर्णस्कमाणिक भवाष्टे पेटे पाणगनाम शुभगेहि जन्माभिषेकोत्सवे हि देवेन्द्र सुन्दर संसार संपातो जनीश्वरः शुभमते सुचंग्रस्वाहर प्रातिहार्य प्रकटितमय मानव रिवानिभाषाभूषाहं श्री शांतिनाथाः प्रत्यत गुणगण रम्यलसम्यहं पातो श्री एकलाभसुचे सचितगण्यपुण्यपुण्याः श्रद्धनः पूजा गुणमणिनमकस्थानकं जनसंगं श्रीनाभेयो जनशमवाह व्योलन्धर्मः चन्दत्कशान्तिकुन्दोः शिशुमनिशिथिलवासपूजामल्लि श्रियंसोजलचरचिरन्द्रोपार्शिनिमिः श्रीवीरचिरिवः प्रेतो चित्रशमङ्गलानिः। ओम जयासु श्रीमद्राजा भूमण्डलाचवर्य महावादवाचुराय वादे पितामह सकलविदुजनः सार्वभौमुकवृदावलिव्रजमन्दिरं पुस्तकचकुन्दकुन्दाने देशागणकरगण्यरं कुष्माणिने वीलब्धवरप्रसन्दरं चामुण्डराय पादरविराजबन्दरं बल्हाळराय जीवरक्षापालकरं श्रीमन्नाह निजगणकस्थान दिल्ली कनकाद्रीश्वेरपुरा सुरापुर संगीतपराक्षेम वीणपुर श्रीमद्दाः बेळगुळसिद्धिसिंहासनाधीश्वराः परं पूज्य जगद्गुरु श्रीमद्विनमः चारुकीर्तिपण्डिताचूड स्वामिजीवर्नामरेस्यः तपोराजमितम्म हरभसज्ज सहस्रधनदत्तावदननां कंडस्फटिका जीर्णजनचैतलकुधारिकोदीर्णः श्रीजिनगन्धोर्गसन्दोः पैतृतमङ्गनः सम्यक्त्वमलङ्कृत समस्त आचार्य परमेष्ठ समस्य परम पूज्याचार्य श्री सुविस्सागरज महाराजवर्नामरेस्य परम पूज्याचार्य श्री वर्धमान महाराजवर्नामरेस्य तस्य तत्संगस्य समस्त उपाध्याय परमेष्ठ समस्य सर्वसाध परमेष्ठ समस्य समस्त आरिका समस्य समस्त क्षुलकाक्षुलके समस्यः परम पूज्य जगद्गुरु स्वस्ति निमद्विनमः चारुकीर्तिपण्डिताचूड स्वामिजीवर्नामरेस्यः मम परिवरस्य श्रीः मानसो निवासिनि श्रीः जिलेशः बाकलीवल्लूर नामदेश तस्मः रायपुर निवासी विवेक जैनौर नामदेश तस्मः जयसिंहपुर निवासी अरण्य शेखर नामदेश तस्मः गौरव श्रीः चिन्मय नामदेशः सीविधावितेवर नामदेश तस्मः श्रीः पूर्णा निवासी अरविंदौर नामस्य मनोहर राव नामदेशः पांधवर नामदेस्य सोनाली नामस्य पुष्पावर नामस्य हर्षल नामस्य मयूर नामस्य प्यारल नामस्य सुप्रियौर नामदेस्यः तस्य गुणमृस्यः गोशुणत समस्त श्रावका श्रावके भावजननः पुण्यऋद्धिशो श्रीमद् बाहुबलिजिनेन्द्र पूजाभिषेकोत्सवैः सावधानः भवन्तु। येनो धृतं भव्यजगब्धवाब्धै रुदन्तमीनः दुरन्तमीनः पूर्णार्थमर्हन्तमयाब्धिशक्तं तं पूर्णकुम्भं मयमुद्धरामः इति देवः कलशोद्धारणं करोमि देहि नमो अर्हतेहि स्वाहा। व्याजात्मं विशङ्कैर्जनमिश्रामिश्राशङ्कैः अच्छाडेरभिषेतले समुद्रैः तीर्थोपनीतजलैः शान्त्याप्याडिकवार्यमूर्तिमलगं देवं जनं स्नापयः। आत्मनिर्जितमहत्त्वाकाशमित्याम्बुषः व्याजात्मं विशङ्कैर्जनमिष्टताविश्राशङ्कैः अच्छाडेरभिषेतले समुद्रे तीर्थोपनीतजलैः शान्त्याप्याडिकवार्यमूर्तिमलगं देवं जनस्नापयः। ॐ ह्रीं श्रीं क्लीं ऐं मरं बं मं अं मं सं सं तं तं पं पं सं सं चीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवार्ष्मन् बाहुबले परमजनदेवाय दिवमः पवित्रतरः क्षीराभिषेकं करोमि ते स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं हरं बं मं अं मं सं सं तं तं पं पं सं सं चीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवार्ष्मन् बाहुबले परमजनदेवाय दिव्यमः हरितचूर्णाभिषेकं करोमि ते स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं हरं बं भं अं मं सं सं तं तं पं पं सं सं चीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवार्ष्मन् बाहुबले परमजनदेवाय दिव्यमः अष्टगन्धाभिषेकं करोमि देहि नमो अर्हतेः स्वाहा। आरभोषु बृहत् तुम्बीरगन्धाम्बिषाः सौरभ्योर्यचैङ्कनेकनिजैः पङ्कापमोदक्षिमां स्वामद्रोषवजीवशक्तिमभिदो भव्यात्मनां भूरिणाः गङ्गायो मलयोपमेन जगताः मे संजनस्नापयः। ॐ ह्रीं श्रीं क्लीं ऐं हरं बं मं अं मं सं सं तं तं पं पं सं सं चीं क्षीं। क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवारिष्मद् बाहुबली परमजिनदेवाय नमः। केसर्याभिषेकं करोमिति स्वाहा। त्रयं तव विभक्ति शशाङ्ककान्ता मुच्चे स्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविरुद्धशोभं प्रख्यापय त्रिजगतं परमेश्वरत्वम्। ॐ ह्रीं श्रीं क्लीं ऐं रहं देवादिविष्मद् बाहुबली परमजनदेवाय नमः। चतत्रिस्थापनं करोमिति स्वाहा। सुरपुष्पवृष्टि दिव्याध्वनिश्च वरमासनञ्च वामण्डलं द्वन्द्वविराजपत्रं सत्यार्तिहार्याणि जिनेश्वराणः। कमलकुलमारकुलकुलारवल्ली कुमरकुरहद्वोतका केतकिनः मरहमालती चम्पकानः जिनचरण अञ्जलं प्रोक्षपामः। ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः। श्रीवीतरागाय नमो नमः। श्रीखण्डोद्भवकर्दमे सुरचुरैः कर्पूरचूर्णिर्मिते सम्मिश्रैरतगन्धरर्नदनदे कासारगोपादुभिः पातुभिः परिपूरितेन कलशैः नान्तिष्पिनेर्नात्मनां शान्त्यर्थं महाशान्तिमन्त्रबडने देवं जिनं स्नापहे, देवं जिनं स्नापहे। ॐ कर्पूरकाश्मीरागुरु मलेजादिक्षोद्रद्रव्यमिश्र निर्णतस्वर्णरिणीयमानः कञ्जकिञ्जलिकः पुञ्जमृदय सद्विलासिनि विलोललोचननीलनीरज जलदा परिपूरितैः परिपूरितसकलजाद्गणविरबन्धरसुगन्धैः अन्धीकृताभिरभीष्टितहेमकुम्भ सन्धारिते दिवदिपधानगन्धैः बन्धुप्रबम्भवृतं मतगातिबन्धं गन्धोदके जिनपदे स्थापयामि शान्तिम्। ॐ ह्रीं श्रीं क्लीं ऐं रहं वं मं हं मं सं सं तं तं पं पं सं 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 झिं क्षिं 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 द्रां द्रां द्रीं द्रीं द्राव्ये द्राव्य नमो रते भगवते श्रीमते। ॐ ह्रीं क्रों च संगस्य पापं गण्डकण्डा हन हन दगदा पच पच पाचे पाच्य कुट कुट शीर्षिग्रजं वं वापा अहः क्षां क्षीं क्षों क्षीं क्षयं क्षों क्षौं शं शः क्षीं भ्रां भ्रीं भ्रूं द्रां द्रीं द्राव्ये द्राव्य नमो अर्हते भगवते श्रीमते। ट ट ट ट श्रीरस्तु तदास्तु सिद्धिरस्तु रुद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। ओं निखिल भवन भवन मङ्गलीभूत जनपदेशं सम्प्राप्तः वरवनकर्पूरकलागुरुकुङ्कुमार्चन्दनाः सुगन्धिबन्धरगन्धद्रव्यसमार सम्बन्धां मधुरं मगलद्गन्धरलं सौरभातिशय समाकृष्ट समाज कपलतलविगलिता मनुकरनिकरत् परमेश्वर पवित्रत्र गात्रस्पर्शनमात्र भूता भगवतीं गन्धोदकधार वर्षणशेषमरदिनं शान्तिं करोतु तदास्तु कान्तिमाविष्करोतु करणं प्राधिकरोतु सौभाग्यं सन्तनोतु आरोग्यं मातनोतु सम्पदं सम्पादयेतु विपदं मासयेतु यशो विकासयेतु मनप्रसादयेतु आर्द्रागेतो श्रीं श्लाघयेतो शुद्धिं शुद्धयेतो बुद्धिं विवर्धयेतो श्रियं पुष्णातो प्रत्यां पुष्णातो अनमतं निवारयेतो मनोरथं परिपूरयेतो परमशुभकाणविदं परममङ्गलविदं परमपावनविदं स्वस्तित्रः स्वस्तिर्वः जिंक्षिमं सहस्यावसनमः स्वाहा। ॐ नमो रते भगवते श्रीमते त्रैलोक्यनाथाय घाते कर्मविनाशिनाय अष्टमहाप्रात्यहारिसहिताय चतुर्विंशतिसहिताय नवकेललब्धे समन्विताय दशविष्णुसहिताय देवादिदेवाय धर्माचक्रधीश्वर धर्मोपदेशकराय चमरा वैरोचनाजितेन प्रभुतेन्द्र समेता मेरुगिरिशेखर शेखरीं भूता पाण्डक शिलातिलिन गन्धोदक परिपूरितन कवचित्रामणिमङ्गलकलशैं त्रिलोक्य परमेश्वरि नमामि शेच्यामि। अं अं ऐं रं क्लीं ब्लूं ध्रां द्रीं द्रामि नमः स्वाहा। ॐ नमरते भगवते श्रीमते श्रीमद् चतुर्विंशतितीर्थंकर परमजनदेवाय श्रीमद् पार्श्वतीर्थंकराय श्रीमद् बाहुबली परमजनदेवाय श्रीमद् रत्नतलंकृताय देवतेजोमूर्ति नमः प्रभामण्डलमणिताय द्वादशगण परमेश्वराय शुक्लदान पवित्राय सर्वज्ञाय स्वयंभवे सिद्धाय बुद्धाय परमात्मने परमसुखाय त्रिलोकमिताय अनंत संसार चक्र प्रवर्तनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रिलोकशंकराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्रफडामण्डलमण्डिताय उपसर्ग विनाशनाय गाते कर्मक्षयंकराय अजराय अमराय अभवाय चतुसंगस्य समस्त आचार्य परमेष्टि समस्या परम पूज्याचार्य श्री सुविसागर महाराज और नामदेस्य तस्य चतुस्संगस्य परम पूज्याचार्य श्री वर्धमान सागर महाराज और नामदेस्य तस्य चतुस्संगस्य समस्त उपाध्याय परमेष्टि समस्त सर्व साधु परमेष्टि समस्त समस्तारिका समस्य समस्ताक्षुलगाक्षुलगे समस्या परम पूज्य जगद्गुरु स्वस्तिमद विनमः चारुकीर्ति पंडिताचुट स्वामी जो नाम ने समस्त जीवान मम श्री श्री पुण्यनिवासन श्री अरविंद जिनो मनोहर रावण भरतवर्नामनेस्य सोनालिवर्नामस्य पुष्पवर्नामनेस्य हर्षलोर्नामनेस्य मयूरवर्नामस्य प्यारलोर्नामनेस्य सुचित्रा प्यारलोर्नामस्य रोहिणी किशोरनामनेस्य सा परिवरस्य श्री अशोक वान्दिवर्नामनेस्य सर्वेश्चिनोर्नामस्य आदिश्चिनोर्नामस्य महावीरवर्नामस्य दिव्यवर्नामनेस्य सा परिवर श्री श्री इंदूर निवासना श्री अशोक कुमार जैन सा आचार्य श्री विभवसा गर्जे महादारुणम तस्य संगस्य श्री बाल ब्रह्मचारी श्री चांदिनी दिदेव श्री बाल ब्रह्मचारी श्री अक्षुजी देव नाम श्री बाल श्री श्री दिदेव नामने दीपेश जगजारी च भाभियोर नामने तस्मृस्य गोष्ठगुणद समस्त श्रावका श्राविके भजन नमः अपमृत्युं चिन्चिन्द बिन्द अंतकामं रतिकामं बलिकामं क्रोधं पापं वैरं वायुधारणं अग्निभयं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वसर्पभयं सर्ववृश्चिकभयं सर्वग्रहभयं आदित्यमाग्रदोषं सर्वचंद्रमाग्रदोषं सर्वकुजमहाग्रदोषं सर्वबुधमहाग्रदोषं सर्वगुरुमहाग्रदोषं सर्वशुक्रमहाग्रदोषं सर्वशनिमहाग्रदोषं सर्वराहुमाग्रदोषं सर्वकेतुमहाग्रदोषं सर्वदोषं सर्वहादिव्याधिं सर्वक्षामडाम्बरं सर्वपरमन्त्रं सर्वात्मघातं सर्वपरघातं सर्वकुक्षिरोगं सर्वाक्षिरोगं सर्वशिरोरोगं सर्वज्वररोगं सर्ववातपित्तरोगं सर्वजठरपिण्डरोगं सर्वहृदयरोगं सर्वनरमारीं सर्वगजमारीं सर्वशमारीं सर्वगोमारीं सर्वमैषमारीं सर्वजमारीं सर्वसस्यमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्ममारीं सर्वलतामारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविषमारीं सर्वक्रूररोगभयवेतलशाकिनी डाकिनिभयं चिन्चिन्नमद्बिन्द सर्ववेदनीयं सर्वमोहनीयं सर्वपस्मारं सर्वदुर्गमं। ॐ सुदर्शनेक्ष महाराजाधिराज चक्रविक्रम सर्वतेज बलशौर्य वीरवशं कुरु कुरु सर्वराजानन्दनं सर्वभव्यानन्दनं सर्वगोकुलानन्दनं सर्वजीवानन्दनं सर्वग्रामनगरकीटकर्मण मणमपतना द्रोणमुखाजनन्दनं कुरु कुरु सर्वलोका सर्वदेश सरस्वतशं कुरु कुरु सर्वानन्दनं कुरु कुरु सर्वदुःखमनहन ददा पच पच पाच्य पाच्य कुट कुट शिरशीघ्र सरोषमान्य हुं फट् ऐश्रं त्रिषु लोकेषु व्याधिन्व्यसनवर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु विधेतिः कल्याणमस्तु कमलामुखे सदास्तु दीर्घायुरस्तु कुलगोत्रसमृद्धिरस्तु आरोग्यमस्तु मनाथफलाप्तिरस्तु भद्रं चनचिन्नपङ्गवभक्तिरस्तु श्रीमज्जैनाजिनाद्यप्रकृतस्याद्भाद्रत्नाकरं सद्धर्मामृतचन्द्रशतगुरुलावण्यरत्नाकरं मोक्षद्वारकवाटपाठप्रणवप्राध्यानरत्नाकरः भौमो भोरगुणकुरोजिते योगीन्द्ररत्नाकरः मुक्तिश्रीवनिताङ्गुरपुण्यरुत्पादकं नागेन्द्र त्रिसेन्द्र चक्रपरिवीराज्याभिषेकोदकं सासज्ञान चरित्रदर्शनता समृद्धि सम्पादकं कीर्तिश्चे साधकं तव जनस्य स्नानस्य गन्धोदकं। नेत्रद्वन्द्वविराजविनाशकरं गात्रं पवित्रीकरं वातोद्विद्यकफालिदोषं गाचञ्च सूत्रं भवि कामालक्ष्ये कुष्ठरोगविषं श्रीमद्बाहुबलजिनेन्द्रपादयुगलस्य स्नानस्य गन्धोदकम्। ॐ नमो रते भगवते श्रीमते प्रक्षिणाशेषदोषाय देवतेजोमूर्ति नमः श्रीमद्बाहुबली परमजनदेवाय शांतिनाथाय शांतिकराय सर्वरोगोपसर्गविनाशनाय सर्वप्रक्षद्रोपद्रविनाशनाय सर्वक्षामडाम्रविनाशनाय ॐ भ्रां ह्रीं ब्रूं ब्रूं अस्य यजमानस्य समस्त जीवान् मम सर्वशान्तिं कुरु गुरु तुष्टिं कुरु गुरु पुष्टिं कुरु गुरु क्षेम कल्याण आयुरारोग्य अभीष्टसिद्धिं कुरु गुरु राष्ट्रेश्वर सिद्धिं वृद्धिं कुरु गुरु नमः स्वाहा। सम्पूजकानां प्रतिपालकानां यतेन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पौरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः। क्षेमं सर्वप्रजानां प्रभवतु बलबन्धार्मिको भूमिपरः काले कान्ये च सम्यक् दर्शन्तु भगवान् व्याधिव्यान्तिविनाशनं दुर्भिक्षं चोरमारिक्षणमपि जगतां मास पूज्यवलोके जैनेन्द्रं धर्मचक्रं प्रभवतु सदनं सर्वसौख्यप्रदानि। यह विधि मंगल आरती कीजे पांच परम पद भजस कलीजे। पहली आरती श्री जिन राजा भवदति पार तार जिहाजा। दूसरी आरती सीधन केरी सुमरन करट मिटे भव फेरी। तीसरी आरती सूर्य मुनीन्द्र जनन मरण दुख दूर करेंद्र। चौथी आरती श्री हुवजाया दर्शन देख पाप पलाया। पांचमी आरती साधु तिमारी कुमति विनाशन शिव अधिकारी। छठी 11 प्रतिमाधारी श्रावक बंधु आनंदकारी। सप्तमी आरती श्री जिनवाणी ज्ञानत स्वर्ग मुक्ति सुखदानी। आठमी आरती बाहुबली स्वामी कड़े तपस्या ओहि मोक्षगामी।